श्रीऋणहर्ता गणेश स्तोत्रम सिंदूरवर्णं द्विभुजं गणेशं लंबोदरं पद्मदले निविष्टं ब्रह्मादिदेवः परिसेव्यमानं सिद्धैर्युतं तं प्रणामि देवं। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। हिरण्यकश्यपादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथ प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितश्छविसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं तवृणहरस्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठेन्नित्यं वर्षमेकं सामहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत्। श्री संकटनाशन गणेश स्तोत्रम्। ओम श्री गणेशाय नमः। नारद उवाच प्रणम्यं शिरसा देव गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यं आयुकामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णप्रिङ्गाक्षं गजवक्त्रं चतुर्थकं लंबोदरं पंचमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णौ तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वासिद्धिकरं प्रभो। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं। जपेत गणपति स्तोत्रं षड्भिर्मासैः फलं लभेत संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। अथ श्री गणेश स्तोत्रम्।
नमामि ते गजाननम् अनन्तमोददायकं समस्तविघ्नहारकं समस्तअघविनाशकं मुदाकरं सुखाकरं मम प्रियगणाधिपं नमामि ते विनायकं हृदयकमलनिवासिनं भुक्तिमुक्तिदायकं समस्तक्लेशवारकं बुद्धिबलप्रदायकं समस्तविघ्नहारकं धूम्रवर्णशोभनम् एकदन्तमोहनं भजामि ते कृपाकरं मम हृदयविहारिणं गजवदन शोभितं मोदकं सदा प्रियं वक्रतुण्डधारकं कृष्णपिच्छमोहनं विकटरूपधारिणं देववृन्दवन्दितं स्मरामि विघ्नहारकं मम बन्धमोचनं सुराणां प्रधानं मूषकं वाहनं रिद्धिसिद्धिसंयुतं भालचन्द्रशोभनं ज्ञानिनां वरिष्ठम् इष्टफलप्रदायकं सदा भावयामि त्वां सगुणरूपधारिणं सर्वविघ्नहारकं समस्तविघ्नवर्जितं विकटरूपशोभनं मनोजदर्पमर्दनं सगुणरूपमोहनं गुणत्रय अतीतं नमामि ते मम प्रिय गणेशं नमामि ते मम प्रिय गणेशं। श्रीऋणहर्ता गणेश स्तोत्रम् सिन्दूरवर्णं द्विभुजं गणेशं लम्बोदरं पद्मदले निविष्टं ब्रह्मादिदेवः परिसेव्यमानं सिद्धैर्युतं तं प्रणमामि देवं सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे हिरण्यकश्यपादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे महिषस्य वधे देव्या गणनाथ प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे भास्करेण गणेशो हि पूजितश्छविसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे इदं तवृणहरिस्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठेन् नित्यं वर्षमेकं सामहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत्। श्री संकटनाशन गणेश स्तोत्रम्। ओम श्री गणेशाय नमः। नारद उवाच
प्रणम्यं शिरसा देव गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुकामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकां तृतीयं कृष्णपृङ्गाक्षं गजवक्त्रं चतुर्थकां लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णौ तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वासिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिस्तोत्रं षड्भिर्मासैः फलं लभेत संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। अथ श्री गणेश स्तोत्रम्। नमामि ते गजाननम् अनन्तमोददायकं समस्तविघ्नहारकं समस्त अघविनाशकं मुदाकरं सुखाकरं मम प्रिय गणाधिपं नमामि ते विनायकं हृदयकमलनिवासिनं भुक्तिमुक्तिदायकं समस्तक्लेशवारकं बुद्धिबलप्रदायकं समस्तविघ्नहारकं धूम्रवर्णशोभनम् एकदन्तमोहनं भजामि ते कृपाकरं मम हृदयविहारिणं गजवदन शोभितं मोदकं सदा प्रियं वक्रतुण्डधारकं कृष्णपिच्छमोहनं विकटरूपधारिणं देववृन्दवन्दितं स्मरामि विघ्नहारकं मम बन्धमोचनं सुराणां प्रधानं मूषकं वाहनं रिद्धिसिद्धिसंयुतं भालचन्द्रशोभनं ज्ञानिनां वरिष्ठं इष्टफलप्रदायकं सदा भावयामि त्वां सगुणरूपधारिणं सर्वविघ्नहारकं समस्तविघ्नवर्जितं विकटरूपशोभनं मनोजदर्पमर्दनं सगुणरूपमोहनं गुणत्रय अतीतं नमामि ते मम प्रिय गणेशं नमामि ते मम प्रिय गणेशं। श्रीऋणहर्ता गणेश स्तोत्रम् सिन्दूरवर्णं द्विभुजं गणेशं लम्बोदरं पद्मदले निविष्टं ब्रह्मादिदेवः परिसेव्यमानं सिद्धैर्युतं तं प्रणमामि देवं सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वतीपुत्रः
ऋणनाशं करोतु मे। हिरण्यकश्यपादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथ प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितश्छविसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं तवृणहरिस्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठेन्नित्यं वर्षमेकं सामहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत्। श्रीसङ्कटनाशनगणेशस्तोत्रम्। ॐ श्रीगणेशाय नमः। नारद उवाच प्रणम्यं शिरसा देव गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुकामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकां तृतीयं कृष्णप्रिङ्गाक्षं गजवक्त्रं चतुर्थकां लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णौ तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वासिद्धिकरं प्रभो। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं। जपेत् गणपतिस्तोत्रं षड्भिर्मासैः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। अथ श्री गणेश स्तोत्रम्। नमामि ते गजाननम् अनन्तमोददायकं समस्तविघ्नहारकं समस्त अघविनाशकं मुदाकरं सुखाकरं मम प्रिय गणाधिपं। नमामि ते विनायकं हृदयकमलनिवासिनं भुक्तिमुक्तिदायकं समस्तक्लेशवारकं बुद्धिबलप्रदायकं समस्तविघ्नहारकं धूम्रवर्णशोभनम् एकदन्तमोहनं भजामि ते कृपाकरं
मम हृदय विहारिणम् गजबदन शोभितं मोदकं सदा प्रियं वक्रतुण्डधारकं कृष्णपिच्छमोहनं विकटरूपधारिणं देववृन्दवन्दितं स्मरामि विघ्नहारकं मम बन्धमोचनं सुराणां प्रधानं मूषकं वाहनं रिद्धिसिद्धिसंयुतं भालचन्द्रशोभनं ज्ञानिनां वरिष्ठम् इष्टफलप्रदायकं सदा भावयामि त्वां सगुणरूपधारिणं सर्वविघ्नहारकं समस्तविघ्नवर्जितं विकटरूपशोभनं मनोजदर्पमर्दनं सगुणरूपमोहनं गुणत्रय अतीतं नमामि ते मम प्रिय गणेशं नमामि ते मम प्रिय गणेशम्। श्रीऋणहर्ता गणेश स्तोत्रम् सिन्दूरवर्णं द्विभुजं गणेशं लम्बोदरं पद्मदले निविष्टं ब्रह्मादिदेवः परिसेव्यमानं सिद्धैर्युतं तं प्रणमामि देवं सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे हिरण्यकश्यपादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे महिषस्य वधे देव्या गणनाथ प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे भास्करेण गणेशो हि पूजितश्छविसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे इदं तवृणहरस्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं सामहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत्। श्रीसङ्कटनाशन गणेश स्तोत्रम्। ॐ श्रीगणेशाय नमः। नारद उवाच प्रणम्यं शिरसा देव गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुकामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपृङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णौ तथाष्टमम्
नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वासिद्धिकरं प्रभो। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं। जपेत गणपतिस्तोत्रं षड्भिर्मासैः फलं लभेत संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। अथ श्री गणेश स्तोत्रम्। नमामि ते गजाननम् अनन्तमोददायकं समस्तविघ्नहारकं समस्त अघविनाशकं मुदाकरं सुखाकरं मम प्रियगणाधिपं। नमामि ते विनायकं हृदयकमलनिवासिनं भुक्तिमुक्तिदायकं समस्तक्लेशवारकं बुद्धिबलप्रदायकं समस्तविघ्नहारकं धूम्रवर्णशोभनम् एकदन्तमोहनं भजामि ते कृपाकरं मम हृदयविहारिणं। गजवदन शोभितं मोदकं सदा प्रियं वक्रतुण्डधारकं कृष्णपिच्छमोहनं विकटरूपधारिणं देववृन्दवन्दितं स्मरामि विघ्नहारकं मम बन्धमोचनं। सुराणां प्रधानं मूषकं वाहनं रिद्धिसिद्धिसंयुतं भालचन्द्रशोभनं ज्ञानिनां वरिष्ठम् इष्टफलप्रदायकं सदा भावयामि त्वां सगुणरूपधारिणं। सर्वविघ्नहारकं समस्तविघ्नवर्जितं विकटरूपशोभनं मनोजदर्पमर्दनं सगुणरूपमोहनं गुणत्रय अतीतं। नमामि ते मम प्रिय गणेशं। नमामि ते मम प्रिय गणेशं। श्रीऋणहर्ता गणेश स्तोत्रम्। सिन्दूरवर्णं द्विभुजं गणेशं लम्बोदरं पद्मदले निविष्टं ब्रह्मादिदेवः परिसेव्यमानं सिद्धैर्युतं तं प्रणमामि देवं। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। हिरण्यकश्यपादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथ प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः
ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितश्छविसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं तवृणहरिस्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठेन्नित्यं वर्षमेकं सामहितः। दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत्। श्रीसङ्कटनाशनगणेशस्तोत्रम्। ॐ श्रीगणेशाय नमः। नारद उवाच प्रणम्यं शिरसा देव गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुकामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकां तृतीयं कृष्णपृङ्गाक्षं गजवक्त्रं चतुर्थकां लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णौ तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं। द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वासिद्धिकरं प्रभो। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम्। जपेत गणपतिस्तोत्रं षड्भिर्मासैः फलं लभेत संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। अथ श्री गणेश स्तोत्रम्। नमामि ते गजाननम् अनन्तमोददायकं समस्त विघ्नहारकं समस्त अघविनाशकं मुदाकरं सुखाकरं मम प्रिय गणाधिपं। नमामि ते विनायकं हृदयकमलनिवासिनं भुक्तिमुक्तिदायकं समस्तक्लेशवारकं बुद्धिबलप्रदायकं समस्तविघ्नहारकं धूम्रवर्णशोभनम् एकदन्तमोहनं भजामि ते कृपाकरं मम हृदयविहारिणं। गजवदन शोभितं मोदकं सदा प्रियं वक्रतुण्डधारकं कृष्णपिच्छमोहनं विकटरूपधारिणं देववृन्दवन्दितं स्मरामि विघ्नहारकं मम बन्धमोचनं। सुराणां प्रधानं मूषकं वाहनं रिद्धिसिद्धिसंयुतं भालचन्द्रशोभनं ज्ञानिनां वरिष्ठं इष्टफलप्रदायकं
सदा भावयामि त्वां सगुणरूपधारिणं सर्वविघ्नहारकं समस्तविघ्नवर्जितं विकटरूपशोभनं मनोजदर्पमर्दनं सगुणरूपमोहनं गुणत्रय अतीतं नमामि ते मम प्रिय गणेशं नमामि ते मम प्रिय गणेशम्।